ध्रुवंधईद्रशाश राष्ट्र धारयता ध्रुव ध्रुवम ध्रुवेण हिषा तस्म देवादिव अयंज ब्रह्म नपति पर्वतिवा विचाचलि इंद्रजिवेह ध्रुवस्तिष्ठा इष्ट्रमु अभिष्ट अदरे सन्तु इन्द्रजिवौ वृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन् इन्द्रयेण मदीधरतु ध्वन देवे जुषता कांसोऽस्मिताभिरञ्जन् प्राकारा ज्वलन्ति भुक्ता तत्पयन्ती पत्नी स्थिता स्वामि श्रियो चन्द्राम् प्रभाषा ज्वलन्ते श्रियम् लोके वजुष्टामुदारा ताम् पद्मिनीम् शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तान् तामृणे वृणे आदित्यवर्णे जातो वनस्पतिस्तव वृक्षोद

ಗಂಧ್ವರ ನಿತ್ಯ ಮೂಮೂರಿ ತಾರಕ ರಾವ್ ಟ್ರಸ್ಟ್ ಭವನ ಶಂಕುಸ್ಥಾಪನ ಮಹೋತ್ಸವ ಶುಭ ಕರ್ಮಿ ಸಂಭವತ್ಯ ಮಂತ್ರಲೋಪೆ ತಂತ್ರಲೋಪೆ ಕ್ರಿಯಲೋಪೆ ಭಕ್ತಿ ಲೋಪೆ ಶಕ್ತಿ ಲೋಪೆ मानम् भवति सदाय पुरुषस्य तेन्द्रियाय शिवेन्द्रिये प्रतिष्ठति एकान्ताय कल्याण निर्धरे धरेऽधिना श्रीवेङ्कड निवासाय श्रीनिवासाय मङ्गलम् सुभगुं शुभौ